श्रीराम कवचम् आजानुबाहुमरविन्ददलायताक्षमा जन्मशुद्धरसः सुमुखप्रसादं श्यामं ग्रहीतसरचापमुदाररूपं रामं सराममभिरामं मनुस्मरामि। ॐ श्रीराम कवचस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः सीता लक्ष्मणोपेतः श्रीरामचन्द्रो देवता वरप्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानं नीलजीमूतसङ्काशं विद्युद्वर्णवराभृतं कोमलाङ्गं विशालाक्षं युवानमतिसुन्दरं सीता सौमित्रिसहितं जटामुकुटधारिणं शासितूणधनुर्बाण पाणिं दानवमर्दनं यदा चौरभये राजभये शत्रुभये तथा ध्यात्वा रघुपतिं क्रुद्धं कालानलसमप्रभं चीरकृष्णाजिनधरं भस्मोद्धूलितविग्रहम् आकर्णाकृष्टविशिखा कोदण्डभुजमण्डितं रणे रिपून् रावणादीन् तीक्ष्णमार्गणवृष्टिभिः संहम्रन्तः महावीर मुग्रमैन्द्रथा स्थितं लक्ष्मणाद्दैर्महावीरैर्व्रतं हनुमदादिभिः सुग्रीवाद्यैर्महावीरैः शैलवृक्षकरोद्यतैः वेगात् करालहुङ्कारैर्भूभुक्कारमहारवैः नदभिः परिवादाद्भिः समरे रावणं प्रति श्रीराम शत्रुसंघान्मे हनमर्दय खादय भूतप्रेतपिशाचादीन् श्रीरामाशु विनाशाय एवं ध्यात्वा जपेद्राम कवचं सिद्धिदायकं सुतीक्ष्णवज्रकवचं शृणुवक्ष्याम्यनुत्तमं श्रीराम पातु मे मूर्ध्नि पूर्वे च रघुवंशज दक्षिणे मे रघुवरः पश्चिमे पातु पावनः उत्तरे मे रघुपतिर्भालं दशरथात्मजः भ्रुवोर्दूर्वादलस्यामसयोर्मध्ये जनार्दनः श्रोत्रं मे पातु राजेन्द्रो दृशो राजीवलोचनः घ्राणं मे पातु राजर्षिर्गण्डो मे जानकीपतिः कर्णमूले खरध्वंसी बालं मे रघुवल्लभः जिह्वां मे वाक्पतिः पातु दन्तपङ्क्ति रघुत्तम ओष्ठौ श्रीरामचन्द्रो मे मुखं पातु परात्परः कंठं पातु जगद्वन्द्यः स्कन्धौ मे रावणान्तकः धनुर्बाणधरः पातु भुजौ
मे बालिमर्दनः शर्वाण्यं गुलिपर्वाणि हस्तौ मे राक्षसान्तकः वक्षो मे पातु काकुत्सः पातु मे हृदयं हरिः स्तनौ सीतापतिः पातु पार्श्वं मे जगदीश्वरः मध्यं मे पातु लक्ष्मीशो नाभि मे रघुनायकः कौशल्यः कटी पातु पृष्ठं दुर्गतिनाशनः गुह्यं पातु ऋषिकेशः शक्तिनी सत्यविक्रमः ऊरुसाङ्गधरः पातु जानुनी हनुमत्प्रियः जङ्गे पातु जगद्व्यापी पादौ मे ताटिकान्तकः सर्वाङ्गं पातु मे विष्णु सर्वसन्धिननामयः ज्ञानेन्द्रियाणि प्राणादीन् पातु मे मधुसूदन पातु श्रीरामभद्रो मे शब्दादीन् विषयानपि द्विपदादीनि भूतानि मत्सम्बन्धीनि यानि च जामदग्नये महादर्प दलनः पातु तानि मे सौमित्रपूर्वजः पातु वागादीनीन्द्रियाणि च रोमाङ्कुराण्यशेषाणि पातु सुग्रीवराज्यदः वाङ्मनो बुद्धहङ्कारै ज्ञानार्ज्ञानकृतानि च जन्मान्तरकृतानि पापानि विविधानि च तानि सर्वाणि दग्ध्वाशु हरदोण्डखण्डनः पातु मां सर्वतो रामः सार्ङ्गबाणधरः सदा इति श्रीरामचन्द्रस्य कवचं वज्रसंहितं गुह्याद्गुह्यतमं दिव्यं श्रुतीक्ष्णमुनिषत्तमो यः पठेत् शृणुयाद्वापि श्रावयेद्वा समाहितः शयाति परमं स्थानं रामचन्द्रप्रसादतः महापातकयुक्तो वा बोधनो वा भ्रूणः तथा श्रीरामचन्द्रकवच पठनात् शुद्धिमाप्नुयात् ब्रह्महत्यादिभिः पापैर्मुच्यते नात्र संशयः सुतीक्ष्ण यथा पृष्टं त्वया मम पुरा शुभं तथा श्रीरामकवचं मया ते विनिवेदितं श्री आनन्दरामायणे मनोहरकाण्डे सुतीक्ष्णागस्त्यसंवादे श्रीरामकवचं सम्पूर्णम् श्रीरामाय नमः श्रीरामाय नमः श्रीरामाय नमः श्रीरामाय नमः श्रीरामकवचम् आजानुबाहुमरविन्ददलायता क्षमा जन्मशुद्धरसः सुमुखप्रसादं श्यामं गृहीतसरचापमुदाररूपं रामं सराममभिरामं मनुस्मरामि ॐ श्रीरामकवचस्य अगस्त्यऋषिः अनुष्टुप्छन्दः सीतालक्ष्मणोपेतः श्रीरामचन्द्रो देवता वरप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं नीलजीमूतसङ्काशं विद्युद्वर्णवरावृतं कोमलाङ्गं विशालाक्षं युवानवमीतं
गानमतिसुन्दरं सीता सौमित्रिसहितं जटामुकुटधारिणं शासितूणधनुर्बाण पाणिं दानवमर्दनं यदा चौरभये राज भये शत्रुभये तथा ध्यात्वा रघुपतिं क्रुद्धं कालानलसमप्रभं चीरकृष्णाजिनधरं भस्मोद्धूलितविग्रहम् आकर्णाकृष्टविशिखा कोदण्डभुजमण्डितं रणे रिपून् रावणादीन् तीक्ष्णमार्गणवृष्टिभिः संहम्रन्तः महावीर मुग्रमैन्द्रथा स्थितं लक्ष्मणाद्धैर्महावीरैर्व्रतं हनुमदादिभिः सुग्रीवाद्यैर्महावीरैः शैलवृक्षकरोद्यतैः वेगात् करालहुङ्कारैर्भूभुक्कारमहारवैः नदभिः परिवादाद्भिः शमरे रावणं प्रति श्रीराम शत्रुसंघान्मे हनमर्दय खादय भूतप्रेतपिशाचादीन् श्रीरामाशु विनाशाय एवं ध्यात्वा जपेद्राम कवचं सिद्धिदायकं श्रुतीक्ष्णवज्रकवचं शृणुवक्ष्याम्यनुत्तमं श्रीराम पातु मे मूर्ध्नि पूर्वे च रघुवंशज दक्षिणे मे रघुवरः पश्चिमे पातु पावनः उत्तरे मे रघुपतिर्भालं दशरथात्मजः भ्रुवोर्दूर्वादलस्यामसयोर्मध्ये जनार्दनः श्रोत्रं मे पातु राजेन्द्रो दृशो राजीवलोचनः घ्राणं मे पातु राजर्षिर्गण्डो मे जानकीपतिः कर्णमूले खरध्वंसी बालं मे रघुवल्लभः जिह्वा मे वाक्पतिः पातु दन्तपङ्क्ति रघुत्तम ओष्ठौ श्रीरामचन्द्रो मे मुखं पातु परात्परः कण्ठं पातु जगद्वन्द्यः स्कन्धौ मे रावणान्तकः धनुर्बाणधरः पातु भुजौ मे बालिमर्दनः शर्वाण्यं गुलिपर्वाणि हस्तौ मे राक्षसान्तकः वक्षो मे पातु काकुत्सः पातु मे हृदयं हरिः स्तनौ सीतापतिः पातु पार्श्वं मे जगदीश्वरः मध्यं मे पातु लक्ष्मीशो नाभि मे रघुनायकः कौशल्यः कटी पातु पृष्ठं दुर्गतिनाशनः गुह्यं पातु ऋषिकेशः शक्तिनी सत्यविक्रमः ऊरुसार्ङ्गधरः पातु जानुनी हनुमत्प्रियः जङ्गे पातु जगद्व्यापी पादौ मे ताटिकान्तकः सर्वाङ्गं पातु मे विष्णु सर्वसन्धिननामयः ज्ञानेन्द्रियाणि प्राणादीन् पातु मे मधुसूदन पातु श्रीरामभद्रो मे शब्दादीन् विषयानपि द्विपदादीनि भूत
भूतानि मत्सम्बन्धीनि यानि च जामदग्नये महादर्प दलनः पातु तानि मे सौमित्रपूर्वजः पातु वागादीनीन्द्रियाणि च रोमाङ्कुराण्यशेषाणि पातु सुग्रीवराज्यदः वाङ्मनो बुद्धहङ्कारै ज्ञानार्ज्ञानकृतानि च जन्मान्तरकृतानि पापानि विविधानि च तानि सर्वाणि दग्ध्वाशु हरदोण्डखण्डनः पातु मां सर्वतो रामः सार्ङ्गबाणधरः सदा इति श्रीरामचन्द्रस्य कवचं वज्रसंयुतं गुह्याद्गुह्यतमं दिव्यं श्रुतीक्ष्णमुनिषत्तमो यः पठेत् शृणुयाद्वापि श्रावयेद्वा समाहितः शयाति परमं स्थानं रामचन्द्रप्रसादतः महापातकयुक्तो वा बोधनो वा भ्रूणः तथा श्रीरामचन्द्रकवच पठनात् शुद्धिमाप्नुयात् ब्रह्महत्यादिभिः पापैर्मुच्यते नात्र संशयः सुतीक्ष्ण यथा पृष्टं त्वया मम पुरा शुभं तथा श्रीरामकवचं मया ते विनिवेदितं श्री आनन्दरामायणे मनोहरकाण्डे सुतीक्ष्णागस्त्यसंवादे श्रीरामकवचं सम्पूर्णम् श्रीरामाय नमः श्रीरामाय नमः श्रीरामाय नमः श्रीरामाय नमः श्रीरामकवचम् आजानुबाहुमरविन्ददलायता क्षमा जन्मशुद्धरसः सुमुखप्रसादं श्यामं गृहीतसरचापमुदाररूपं रामं सराममभिरामं मनुस्मरामि ओमस्य श्रीरामकवचस्य अगस्त्यऋषिः अनुष्टुप्छन्दः सीतालक्ष्मणोपेतः श्रीरामचन्द्रो देवता वरप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं नीलजीमूतसङ्काशं विद्युद्वर्णवराभृतं कोमलाङ्गं विशालाक्षं युवानमतिसुन्दरं सीता सौमित्रिसहितं जटामुकुटधारिणं शासितूणधनुर्बाण पाणिं दानवमर्दनं यदा चौरभये राज भये शत्रुभये तथा ध्यात्वा रघुपतिं क्रुद्धं कालानलसमप्रभं चीरकृष्णाजिनधरं भस्मोद्धूलितविग्रहम् आकर्णाकृष्टविशिखा कोदण्डभुजमण्डितं रणे रिपून् रावणादीन् तीक्ष्णमार्गणवृष्टिभिः संहम्रन्तः महावीर मुग्रमैन्द्रथा स्थितं लक्ष्मणाद्धैर्महावीरैर्व्रतं हनुमदादिभिः सुग्रीवाद्यैर्महावीरैः शैलवृक्षकरोद्यतैः वेगात् करालहुङ्कारैर्भूभुक्
हुङ्कार महारवैः नदभिः परिवादाद्भिः शमरे रावणं प्रति श्रीराम शत्रुसंघान् में हनमर्दय खादय भूत प्रेत पिशाचादीन् श्रीरामाशु विनाशाय एवं ध्यात्वा जपेद् राम कवचं सिद्धिदायकं श्रुतीक्ष्ण वज्र कवचं शृणुवक्ष्याम्यनुत्तमं श्रीराम पातु मे मूर्ध्नि पूर्वे च रघुवंशज दक्षिणे मे रघुवरः पश्चिमे पातु पावनः उत्तरे मे रघुपतिर्भालं दशरथात्मजः भ्रुवोर्दूर्वादलस्यामसयोर्मध्ये जनार्दनः श्रोत्रं मे पातु राजेन्द्रो दृशो राजीवलोचनः घ्राणं मे पातु राजर्षिर्गण्डो मे जानकीपतिः कर्णमूले खरध्वंसी बालं मे रघुवल्लभः जिह्वा मे वाक्पतिः पातु दन्तपङ्क्ति रघुत्तम ओष्ठौ श्रीरामचन्द्रो मे मुखं पातु परात्परः कण्ठं पातु जगद्वन्द्यः स्कन्धौ मे रावणान्तकः धनुर्बाणधरः पातु भुजौ मे बालिमर्दनः शरवाण्यं गुलिपर्वाणि हस्तौ मे राक्षसान्तकः वक्षो मे पातु काकुत्सः पातु मे हृदयं हरिः स्तनौ सीतापतिः पातु पार्श्वं मे जगदीश्वरः मध्यं मे पातु लक्ष्मीशो नाभि मे रघुनायकः कौशल्यः कटी पातु पृष्ठं दुर्गतिनाशनः गुह्यं पातु ऋषिकेशः शक्तिनी सत्यविक्रमः ऊरुसाङ्गधरः पातु जानुनी हनुमत्प्रियः जङ्गे पातु जगद्व्यापी पादौ मे ताटिकान्तकः सर्वाङ्गं पातु मे विष्णु सर्वसन्धिर्नामयः ज्ञानेन्द्रियाणि प्राणादीन् पातु मे मधुसूदन पातु श्रीरामभद्रो मे शब्दादीन् विषयानपि द्विपदादीनि भूतानि मत्सम्बन्धीनि यानि च जामदग्नय महादर्प दलनः पातु तानि मे सौमित्रपूर्वजः पातु वागादीनीन्द्रियाणि च रोमाङ्कुराण्यशेषाणि पातु सुग्रीवराज्यदः वाङ्मनो बुद्धहङ्कारै ज्ञानार्ज्ञानकृतानि च जन्मान्तरकृतानि पापानि विविधानि च तानि सर्वाणि दग्ध्वाशु हरदोण्डखण्डनः पातु मां सर्वतो रामः सार्ङ्गबाणधरः सदा इति श्रीरामचन्द्रस्य कवचं वज्रसंहितं गुह्याद्गृह्यतमं दिव्यं
श्रुतीक्ष्णमुनिषत्तमो यः पठेत् शृणुयाद्वापि श्रावयेद्वा समाहितः शयाति परमं स्थानं रामचन्द्रप्रसादतः महापातकयुक्तो वा बोधनो वा भ्रूढः तथा श्रीरामचन्द्रकवच पठनात् शुद्धिमाप्नुयात् ब्रह्महत्यादिभिः पापैर्मुच्यते नात्र संशयः भो सुतीक्ष्ण यथा पृष्टं त्वया मम पुरा शुभं तथा श्रीरामकवचं मया ते विनिवेदितं श्री आनन्दरामायणे मनोहरकाण्डे सुतीक्ष्णागस्त्यसंवादे श्रीरामकवचं सम्पूर्णम्। श्रीरामाय नमः। श्रीरामाय नमः। श्रीरामाय नमः। श्रीरामाय नमः।